कुर्मः। ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितं प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। एकवारम् उच्चारणं कुर्मः। रूपं दृश्यं लोचनं दृक् रूपं दृश्यं लोचनं लोचनं दृक् तदृश्यं दृक्तु मानसम् तदृश्यं दृक्मानसं दृश्याधिवृत्तयः साक्षी दृश्यादिवृत्तयः दृगेव न तु दृश्यते दृगेव न दृश्यते नीलपीतस्थूलसूक्ष्म नीलपीतस्थूलसूक्ष्म ह्रस्वदीर्घादिभेदतः ह्रस्वदीर्घादिभेदतः नानाविधानि रूपाणि नानाविधानि रूपाणि पश्येल्लोचनमेकधा पश्येल्लोचनमेकधा आन्ध्यमान्द्यपटुत्वेषु आन्ध्यमान्द्यपटुत्वेषु नेत्रधर्मेषु चैकधा नेत्रधर्मेषु चैकधा संकल्पयेन्मनः श्रोत्र संकल्पयेन्मनश्रोत्र त्वगादौ योच्यतामिदम् कामः संकल्पसन्देहौ श्रद्धा श्रद्धे धृतितरे धीर्धीर्धीरित्येवमादि भासयत्येकधा चितिः नोदेति नास्तमेत्येषा
वेदिनास्तवेषा न वृद्धिं याति न क्षयम् वृद्धिं याति न क्षयम् स्वयं विभात्यथा ज्ञानी स्वयं स्वयं विभात्यथान्यानि भासयेत् साधनं विना भासयेत् साधनं विना इच्छायावेशतो बुद्धौ चिच्छायावेशतो बुद्धौ आनन्धीस्तु द्विधा स्थिता स्थिता एकाहङ्कृतिरन्या स्यात् तः करणरूपिणी छायाहङ्कारयोरैक्यम् तप्तायः पिण्डवन्मतम् तदहङ्कारतादात्म्यात् देहश्चेतनतामगात् अत्र द्रष्टा इति विवेकः प्रचलति। द्रष्टा कः इति दृश्यं च द्रष्टा च द्वयोः मध्ये तादात्म्यम् इत्यस्मात् कारणात् किं दृश्यं कः द्रष्टा इति एषा या स्पष्टता वर्तते अस्पष्टता वर्तते तदर्थं तत् स्पष्टीकर्तुम् अत्र उच्यते। एतावता यदुक्तं चितिः एव द्रष्टा इति, परन्तु चितिः यदा द्रष्टा इति उच्यते तदा तत्रापि जीवः इति अस्ति। अतः जीवः इति वास्तविकतया जीवः इत्युक्ते कः? जीवः इत्यपि जीवत्व आरोपणं चितौ चैतन्ये। अतः इदानीमपि द्रष्टा इति एतद् यदुच्यते तत् भोक्ता च द्रष्टा च इति किञ्चित् विवेचनं कुर्मः तर्हि केवलं पश्यति सः द्रष्टा अथवा द्रष्टा एव कर्ता अपि भोक्ता अपि। यथा द्रष्टृत्वेन द्रष्टा तर्हि कर्तृत्वेन कर्ता भोक्तृत्वेन भोक्ता। एवं न्यायेन पश्यामः चेत् द्रष्टा अपि कर्ता भोक्ता इत्येव। परन्तु विचारं कुर्मः तर्हि यदि साक्षी इति पदस्य विचारः क्रियते साक्षी द्रष्टा इति यदा उच्यते तदा कर्ता कश्चन अन्यः भवति, तस्य परिणामः कुत्रचित् अन्यत्र भवति। अर्थात् कर्ता कर्तुः विषयः कर्तुः विषयस्य परिणामः अन्यत्र भवति। एवं चेत् साक्षी कः भवति? साक्षी तु यः एतत् सर्वं दृष्टवान् भवति सः एव साक्षी। दृष्टवान् भवति सः तु कर्ता नास्ति, कर्ता नास्ति चेत् सः भोक्ता अपि नास्ति। एवं यदा पदयोर्मध्ये विचारं कुर्मः अथवा पदेषु विचारं कुर्मः तदा द्रष्टा साक्षी इति यदा वक्तव्यं भवति तदा तत्र द्रष्टृत्वं यदस्ति तत् कर्तृत्वसदृशं भोक्तृत्वसदृशम् अर्थात् तत्समानं न भवति। अतः तत्र विचारः आवश्यकः भवति। एवं चेत् द्रष्टृत्वम् अपि तस्मिन् आरोपितम् अर्थात् तस्य आरोपणमस्ति। यदि तस्य आरोपणमस्ति चेत् सः यः द्रष्टा साक्षी इति उच्यते
मूलतः तस्य स्वभावः स्वरूपं किम् इति प्रश्नः भवति। अतः तदर्थं विचारः क्रियते। एवम् अत्र एतस्मिन् श्लोके यदुच्यते एतस्य मूलं 12 श्लोके उच्यते जीवत्वम् इति, सः जीवः इति तत्र उच्यते। अत्र पूर्वश्लोके यदुक्तं चैतन्यस्य छाया, चिच्छाया अर्थात चित् प्रतिबिंबः, तथा च बुद्धिः अंतःकरणम्, अंतःकरणे चैतन्यस्य प्रतिबिंबत्वं, प्रतिबिंबपातः अर्थात आभासः, तदेव अत्र उक्तं चित् आवेशः अर्थात चिच्छायायाः प्रवेशः, चिच्छायाः प्रवेशः अर्थात चिदाभासत्वं तत्र प्राप्तव्यं तदेव। एवं अंतःकरणे इत्युक्ते एकम् अंतःकरणम् एकं च चैतन्यम्, चैतन्यस्य छाया अंतःकरणे आपतितम्, चैतन्यस्य छाया आभासत्वम्, आभासता यदा अंतःकरणे आपतिता तदा तस्मिन् अंतःकरणे कश्चन विकारः उत्पद्यते। कः विकारः? अंतःकरणं स्वाभाविकतया जड़पदार्थः अस्ति, तस्मिन् जड़पदार्थे चेतनता, चेतनत्वम् इति प्राप्यते। चेतनत्वं कुतः प्राप्यते? चैतन्यात् प्राप्यते। परं चेतनत्वं, चैतन्यत्वं प्राप्तुम् अत्र कश्चन संबंधः कल्पनीयः भवति। संबंधं विना, संयोगं विना तद् न शक्यते। अतः सः संबंधः कथं भवेत्, कथम् आगच्छेत्, एतस्य उल्लेखः अग्रिमश्लोके क्रियते। एवं चेत् संबंधं प्राप्य, कथंचिदपि संबंधं प्राप्य यदा अयमन्तः एतदन्तःकरणम्, एतस्मिन् अंतःकरणे चैतन्यत्वं यत् प्राप्तं तदा चैतन्यत्वं प्राप्य चैतन्यतायाः कारणेन अंतःकरणे वृत्तिः, एका वृत्तिः उत्पद्यते। इदानीम् अंतःकरणस्य एका वृत्तिः एषाया उत्पद्यते, सा वृत्तिः अहम् इति वृत्तिः भवति। अर्थात अहम वृत्तिः इति एका वृत्तिः। पुनः अहम् इति अस्ति चेत् तस्मिन् एव, अर्थात एषाया अहम वृत्ति तस्मिन् अहमी तस्यां वृत्तौ स्वयमेव द्रष्टृत्वं, कर्तृत्वं, भोक्तृत्वं इत्यादिकमपि अनुभूयते। यदा द्रष्टृत्वम् इति अनुभूयते तदा अहं द्रष्टा इति भवति। यदा कर्तृत्वम् इति अनुभूयते अहं कर्ता इति भवति। भोक्तृत्वम् इति अहं भोक्ता इति भवति। एवं क्रियाम् अधिकृत्य, तथैव देहम् अधिकृत्य, मनः अधिकृत्य, बुद्धिम् अधिकृत्य तस्मिन् भिन्न भिन्न रूपेण एषा अहं वृत्तिः तिष्ठति। अतः एषा अहं वृत्तिः एव अहंकारः इति उच्यते। अहं अहं करोति इति अहंकारः। अहमिति, अहमिति, को भवान्, अहमिति, का भवति, अहमिति, कः सः, अहमिति। यदा अहम् अहम् इति व्यवहारः क्रियते अतः अहंकारः इति उच्यते। अहं वृत्तिः। इदानीम् अहं वृत्त्या एव विषयः अपि बुध्यते, विषयः अपि अवगम्यते। अहं वृत्त्या एव अहम् अमुकं दृष्टवान्, अमुकम्
आहूतवान्, अमुकम् उक्तवान्, अमुकं कार्यं कृतवान् इति तत्रापि भवति। अतः तत्र अमुकं दृष्टवान् इत्युक्ते अमुकस्य ज्ञानम् इति अभवत्। यदा अमुकम् अमुकम् इति प्रतीयते तद् ज्ञायते तदा इदं वृत्ति इति उच्यते। अर्थात् इदम् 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 अहम् इति एका वृत्तिः, इदम् इति एका वृत्तिः। एवं वृत्ति द्विधा भवति। इदं वृत्ति यदा भवति तदा इदं तया विषय ज्ञानाय तेन एव कर्त्रा प्रमात्रा प्रमाण प्रमेय व्यवहारः क्रियते। अर्थात चक्षुरादि इंद्रियाणां व्यवहारं करोति, तैः इंद्रियैः विषयम् अवगच्छति, विषय ज्ञानं प्राप्नोति। यदा चक्षुरादि इंद्रियैः विषय ज्ञानं प्राप्नोति तदा सः विषयः यस्य विषयस्य ज्ञानं भवति तद् ज्ञानमेव प्रमा इति उच्यते। अतः प्रमा उत्पत्तये प्रमोत्पत्तये विषयः आवश्यकः, विषयं विना ज्ञानं न भवेत्। अतः विषयः एव प्रमेयः भवति। प्रमेयः विषयः, प्रमेयं यदा अवबुध्यते ज्ञायते जानाति तदा प्रमा इति उच्यते। इदानीं प्रमेयं ज्ञातुम् इंद्रियाणाम् आवश्यकता भवति। यतः विषयः यादृशः, यदि विषयः रूपमस्ति तर्हि चक्षुरिन्द्रियम् आवश्यकम्। यदि विषयः स्वादः अस्ति तर्हि स्वादेन्द्रियम् आवश्यकम्। यदि विषयः स्पर्शः अस्ति तर्हि त्वगिन्द्रियम् आवश्यकम्। यादृशः विषयः तादृशम् इन्द्रियम्। तदेव इन्द्रियं तं विषयं प्रमाणयति, स्पष्टीकरोति। इदमित्थम् इति, एतदेवम् इति, तदेव इन्द्रियं वदति। अतः इन्द्रियं भवति तस्य तस्य विषयस्य कृते प्रमाणम्। इत्युक्ते अहं मम चक्षुरादि इन्द्रियस्य यत् प्रमाणम् इति इदानीम् उक्तं तेषाम् इन्द्रियाणाम् उपयोगं करोमि। तैः इन्द्रियैः विषयान् अवगच्छामि। विषयानाम् अवगमनम् एव ज्ञानं, तदेव प्रमा। अतः प्रमाता प्रमाण प्रमेय व्यवहारं करोति, तस्मात् प्रमा उत्पद्यते। इदानीम् अत्रापि प्रमेयम् अवगन्तुं प्रमाता प्रमाणस्य उपयोगं करोति, इत्युक्ते इन्द्रियाणाम् उपयोगं करोति। अतः इन्द्रियाणाम् उपयोगं करोति अर्थात् चक्षुरिन्द्रियं यदा उद्घाटयामः तदा विषयदर्शनं भवति। विषयः समीपे अपि, अत्यन्त समीपे अपि, दूरे अपि भवितुमर्हति। अतः विषयं यावत् चक्षुरूपा अर्थात् एषा प्रमाणभूता, एषा या अंतःकरणस्य वृत्ति अस्ति, सा एव वृत्ति विषयदेशं प्रति व्याप्नोति। विषयदेशं व्याप्य विषयम् अवगमयति। अतः एषा अपि वृत्तिः अंतःकरणस्य एव अस्ति। एवं अंतःकरणस्य एषा या वृत्तिः विषयदेशं प्राप्य विषयं बोधयति। विषयः यदा अवबुद्धः तदा इदमित्थम् इति बोधः भवति। इति बोधः एव प्रमा अस्ति। अतः प्रमा अपि अंतःकरणस्य एव वृत्तिरस्ति। अंतःकरणस्य एषा वृत्तिः प्रमारूपेण इदं वृत्तिरुच्यते। अंतःकरणस्य प्रमोत्पादनाय ज्ञानाय ज्ञानोत्पादनाय या वृत्तिः मध्ये साधनत्वेन अस्ति सा वृत्ति करणात्मिका वृत्तिरिति उच्यते। अतः एका अहं वृत्तिः, द्वितीया एषा या इदं वृत्तिः, तदर्थं व्यवहाराय करणात्मिका वृत्तिः, साधनात्मिका वृत्तिः, मनः, इंद्रियाणि, बुद्धिः इत्यादीनि।
एवं एतानि सर्वाणि अपि अधिकृत्य स्वीकृत्य अन्ततो गत्वा अन्तःकरणस्य चतुर्धा विभागः क्रियते। तत्र अहं वृत्तिमधिकृत्य अहंकारः इति उच्यते। अन्याः याः वृत्तयः सन्ति ताः अधिकृत्य मनः बुद्धिः चित्तम् इति उच्यते। आहत्य मनः बुद्धि मनः इत्यादिकं यदस्ति चित्तम् इत्यादिकं यदस्ति तत्सर्वम् इति एकस्मिन् पक्षे आचार्यः स्थापयति। अहम् इति एकस्मिन् पक्षे आचार्यः स्थापयति। वयम् एकस्मिन् पक्षे स्थापयित्वा अवगन्तुं व्यवहर्तुं शक्नुमः अथवा भिन्न भिन्न पक्षेषु स्थापयित्वा भिन्नं भिन्नं चतुर्धापि विभागः तु कथमपि कर्तुं शक्यते। उदाहरणं यथा एतस्यां कक्षायां भवन्तः सन्ति सर्वे सन्ति अत्र अहम् इच्छामि चेत् द्विधा विभागं कर्तुं शक्नोमि। एकं भगिन्यः एकं भ्रातरः इति द्विधा विभागः हुआ। इदानीं यदि अहम् इच्छामि चेत् भगिन्यः भ्रातरः इति अपेक्षया अहं देशम् अधिकृत्य करोमि। अमेरिकायां सन्ति ते, कनाडायां सन्ति ते, भारते सन्ति ते इति विभागं कर्तुं शक्नुमः। अथवा अमेरिकायां ये भारतस्य उत्तरक्षेत्रतः सन्ति ते, दक्षिणक्षेत्रतः सन्ति ते एवमपि विभागं कर्तुं शक्नुमः। अथवा वयः दृष्ट्वा अपि विभागं कर्तुं शक्नुमः। ये न्यूनवयस्काः सन्ति ते, ये अधिकवयस्काः सन्ति ते एवमपि विभागं कथञ्चित् अपि विभागं कर्तुं शक्नुमः। सर्वोऽपि विभागः अवबोधाय ज्ञानाय व्यवहाराय भवति। तेन तथा व्यवहारः क्रियते। अतः अंतःकरणम् एवं विभज्यते। एकः तत्र अहङ्कृति रूपः अपरा च अंतःकरण रूपिणी इति उक्तम्। एवं चेत् अत्र अंतःकरण रूपत्वं कथं प्राप्यते इति प्रश्नः भवति। यतः चितिः चैतन्यं तु स्वयं असंगमस्ति, असंगस्य संगः न संभवति। असंगस्य संगः न संभवति चेत् तत्र परस्परं धर्मः कथं प्राप्यते। परस्परं धर्मं प्राप्तुमपि सम्बन्धः आवश्यकः। सम्बन्धः द्विनिष्ठः भवति। अतः शेषे सम्बन्धः इति सूत्रेण षष्ठी विभक्ति भवति। द्विनिष्ठ इत्युक्ते एकं तु अहं, द्वितीयं मया सह सम्बद्धः। मया सह सम्बद्धः यः अस्ति सः मम, अहं च मम च। एवं चेत् सम्बन्धः यदा द्विनिष्ठः अस्ति तत्र अपरस्य आवश्यकता भवति। अपरस्य आवश्यकता भवति, परन्तु अपरः यदि असंगः अपरेण सह सम्बन्धः कथं भवेत्। अपरः असंगः चेत् अपरेण सह सम्बन्धः यदा न संभवति तदा कथं परस्परं धर्मः विचिन्त्यते। एकं तु जडम् एकं चेतनं। जडचेतनयोः जडे चेतनत्वं कथं प्राप्यते। अतः सा व्यवस्था काचित् चिन्तनीया भवति। तदर्थम् अग्रिमश्लोकद्वारा तत् सूच्यते। अग्रिमश्लोके वयं तद अर्थं सामान्यं दृष्टवन्तः आस्म। छाया अहङ्कारयोः ऐक्यम् कथमस्ति। तप्तायः पिण्डवत् मतम्। मतम् इत्युक्ते अभिज्ञातम्। अर्थात् तप्तायः, आयः इत्युक्ते अयः, अयस् लोहः। लोहः इत्युक्ते एकम् आकारं स्वीकृत्य अयोगोलः। अयोगोलः अयः स्वाभाविकतया भारयुक्तः, आकारयुक्तः, उष्णतारहितः एवं वैशिष्ट्यानि सन्ति तत्र।
तनिष्क भगिनी भवती म्यूट करोतु, भवती म्यूट करोतु, भवत्याः गृहस्य शब्दः आगच्छति। तनिष्क भगिन्या म्यूट क्रियते। एतदर्थमेव वदामि, सर्वेषां मुखम् आवश्यकं भवति, अन्यथा न ज्ञायते कः पठति कः किं करोति। एवं चेत् एकः तु जडपदार्थः, एकः चेतनः। जडपदार्थे चेतनत्वं यदा प्राप्यते तदा चेतनत्वं प्राप्तुं द्वयोः कश्चन सम्बन्धः कल्पनीयः भवति। तं सम्बन्धम् अत्र सूचयति, कल्पयति। एकं तु कथं परस्परं धर्माध्यारोपणं भवति, एकैकस्य धर्मः अपरस्मिन् कथं प्राप्यते इति एतत् प्रथमं निरूपयति। यथा तप्तायः, आयः तप्तः, तप्तः आयः इति तप्तायः, आयः इत्युक्ते अयोगोलः इति चिन्तयामः। अयस्खण्डः, आयस्खण्डः, एकः अयस्खण्डः कश्चन अयोगोलः अग्निसम्पर्कं प्राप्नोति, अग्नि प्रज्वलिता अस्ति, तन्मध्ये अयोगोलः पतितः उत स्थापितः। कथमपि कालांतरे अग्निसंबंध द्वारा, अग्निसंपर्क द्वारा अयं गोलः तप्तः भवति। यदा अयं गोलः तप्तः भवति तदा तस्य गोलकस्य, अयोगोलस्य रूपम् अग्निरूपं भवति, ताम्रवर्णः भवति। यः अयोगोलः कृष्णवर्णीयः आसीत् सः ताम्रवर्णत्वं प्राप्नोति। पुनः यः अयोगोलः हस्तात् अथवा हस्ते स्वीकर्तुं शक्यते स्म, सः अयोगोलः इदानीं हस्तस्पर्शः अपि तस्मिन् न शक्यते, तावत् उष्णः अस्ति। अतः तस्मिन् अयोगोलके अग्निधर्माः तस्मात् प्रविष्टाः। अग्निधर्म प्रवेशः एव अग्निधर्माध्यारोपणमिति उच्यते। अग्निधर्मारोपणः रोपणम्। एवं अयोगोलके यथा अग्निधर्माः तथैव अग्नौ भारः नासीत्, आकारः नासीत्, कृष्णवर्णः नासीत्। अग्नौ तु कृष्णवर्णस्य आरोपणं न शक्यते, यतः अग्निः स्वयं, तथा परम अग्नौ भारस्य आरोपणम् अभवत्। यदा अग्नौ भारस्य आरोपणम् अभवत्, अग्नौ आकारस्य आरोपणम् अभवत्, गोलः इति। अतः अग्नेः यस्मिन् आकारः नासीत् तस्मिन् आकारः, भारः नासीत् तस्मिन् भारः। तावदेव न, गच्छता कालेन अयोगोलके विद्यमानः अग्निः न तिष्ठति। यदा विद्यमानः अग्निः न तिष्ठति तदा किम् उच्यते? अग्निः शान्तः, गतः, समाप्तः। अग्निः तु न शान्तः, न गतः, न समाप्तः। स्वरूपत्वेन यदि समाप्तः चेत् पुनः कुत्रापि अग्निदर्शनमेव न सम्भवति। तथापि किमुच्यते? अतः यः अग्निः सदा सर्वदा विद्यते जगति, यतः अग्निः इति पंचभूतेषु एकं भूतमस्ति, तस्य अग्नेः अग्नौ तस्मिन् किमस्ति? आरोपणं समाप्ति इति आरोपणं भवति। असमाप्तस्य समाप्तिरिति उच्यते। तथैव चैतन्यस्यपि धर्माः, देहस्यपि धर्माः, इन्द्रियाणामपि इत्यादि परस्परम् आरोपणेन एषा स्थितिः उत्पद्यते इति कथनस्य अभिप्रायः अस्ति। तप्तायः पिण्डवत् यथा अयोगोलः
अग्नौ अग्निसंपर्कं प्राप्य अग्निवत् प्रतीयते तथैव अयम् अंतःकरणं यद्यपि जडं तथापि चिदाभास संपर्कं प्राप्य चिदाभासत्वं प्राप्य अनुभूय स्वयं चिदाभास स्वयं चित् इव प्रतीयते अर्थात चैतन्यता तत्र प्रतीयते अनुभूयते इति अतः तदहंकार तादात्म्यात् तस्मात् तत् अहंकार तादात्म्यं प्राप्य अहंकार तादात्म्यं प्राप्य अर्थात अहंकारः अंतःकरणं यदस्ति तस्मिन् अंतःकरणे चैतन्यस्य आभासं प्राप्य प्रतिबिम्बनं प्राप्य स्वयं अंतःकरणम् अपि चेतनतामगात् चेतनत्वं प्राप्नोति चेतन इव प्रतीयते अहम् इति वृत्ति तत्र उत्पद्यते एतावता चेतनत्वं न आसीत् इति कारणात् अंतःकरणे अहम् इति वृत्तिः नासीत् इदानीम् अहं वृत्तिः उत्पन्ना कस्मात् चेतनतायाः कारणेन यथा अयो गोलः गोलः लोहः एतावता अहमग्निः इति वक्तुं न शक्नोति स्म अग्निसंपर्कं प्राप्य चिन्तयतु यदि अयो गोलः वदति चेत् किं वदेत् अहमग्निः अस्मि मत्तः दूरे तिष्ठतु ज्वालयिष्यामि इति सः वदेत् खलु वक्तुं न शक्नोति इति पृथक् विषयः परन्तु यदि शक्नोति तर्हि एवं वदेत् एवमेव अत्र अंतःकरणस्य स्थितिः अंतःकरणं स्वयं वक्तुं न शक्नोति परन्तु चैतन्य सामर्थ्येन तस्मात् कारणात् इदानीम् अहम् इति वृत्तिः इदम् इति वृत्तिश्च द्विधा वृत्तिः तत्र प्राप्ता इदम् इति इदं तया अहं तया इति तात्पर्यं साधनमपि अंतःकरणमपि अधिकृत्य अंतःकरणस्य वृत्तयः इति एतदेव अंतःकरणमिदानीं कार्यम् अभिमानम् एतत् सर्वं कर्तुं सिद्धमस्ति अतः अहंकारतादात्म्यात् देहः चेतनतां प्राप्नोति देहः चेतनतां प्राप्नोति अत्र स्थितिः कथं भवति वस्तुतः अयम् अध्यासः एकं तु अर्थाध्यासः अपरं ज्ञानाध्यासः इति द्विधा विभागीकृत्य विभज्य अस्माभिः अवगन्तव्यम् अर्थाध्यासः इत्युक्ते विषयाध्यासः लौह रूप विषये अग्नि रूप विषयस्य अध्यासः लौहे लौहः इति बोधः तस्मिन् स्थाने अग्निः इति बोधः इति ज्ञानाध्यासः यथा रज्जुः इति एकः पदार्थः तत्र अयं सर्पः इति बोधः अतः यत्र यस्मिन् सर्पः न आसीत् न च अस्ति न च भविष्यति तत्र तस्मिन् अयं सर्पः इति बोधः अतः आदौ सर्परूप विषयस्य अध्यासः रज्ज्वायां कथं रज्जुः आकारेण यावती अस्ति सर्पस्यपि आकारः तावानेव संभवति रज्जुः स्थौल्येन यावती अस्ति स्थूलताम् अधिकृत्य यावती अस्ति तावान् एव तावदेव स्थौल्यं तावती एव स्थूलता सर्पस्यपि भवेत् तावदेव न यदि सर्पस्य मुखे जिह्वा लपलपायते चेत् सा जिह्वा अपि रज्ज्वायां द्वित्राणि सूत्राणि बहिः आगतानि भवन्ति तानि सूत्राणि एव जिह्वा इव प्रतीयन्ते इत्युक्ते आरम्भे रज्जु इति विषयः तस्मिन् स्थाने सर्पः इति विषयः
अतः विषयस्य अध्यासः। तदनन्तरं न रज्जुः रज्जुः इति न प्रतीयते, अयं सर्पः इति प्रतीयते। सः अध्यासः ज्ञानाध्यासः, अर्थाध्यासः ज्ञानाध्यासः इति भवति। इदानीं चैतन्यम् अंतःकरणम् इति एतद्द्वयम् अधिकृत्य पश्यामः चेत् अंतःकरणे चेतनत्वं न आसीतेव। चेतनत्वम् इति यत् आगतं तत् चेतनत्व आगतमेव, यदागतं तदेव विषयाध्यास अर्थाध्यास इति उच्यते। पुनः अहम् इति वृत्तिः यदा प्राप्ता तदा ज्ञानाध्यासः इति उच्यते। एवं समस्या केवलम् अर्थाध्यासेन कदापि नास्ति। रज्जुः अस्ति, सर्पस्य ध्यासः अभवत्, चिन्ता मास्तु। परन्तु भवान् पलायनं कदा करिष्यति? अयं सर्पः इति पश्यति तदा एव। अयं सर्पः इति ज्ञानं यदा भवति तदा एव। अतः समस्या ज्ञानाध्यासे अस्ति, अर्थाध्यासे तु समस्या नास्ति इति वक्तुं शक्यते। अस्ति चेत् भवतु, किं तेन, परन्तु यदा ज्ञानम् अस्ति चेत् एव। अतः अहं दुःखी अहं सुखी इति ज्ञानमेव पीडयति। अन्यथा यावदपि धनमस्ति भवतु, समस्या नास्ति, परन्तु अहं धनिकः अस्मि तत्र समस्या भवति। एवं समस्याः तत्रैव उद्भवन्ति इति सामान्यः बोधः। अतः समस्याः यत्र उद्भवन्ति ऑपरेशन् अपि तत्रैव करणीयं भवति, शल्यमपि शल्यचिकित्सा अपि तत्रैव करणीया भवति। इत्युक्ते अन्तःकरणे चैतन्यस्य आभासः अस्ति, प्रतिबिम्बनम् अस्ति, तत्र किञ्चिदपि प्रॉब्लम नास्ति। भवतु, अस्ति चेत् भवतु, चिन्ता नास्ति। चिन्ता कदा उद्भूयते? यदा अहम् इति वृत्तिः तत्र आरभ्यते तदा। अतः जीवत्वं यदस्ति तद् जीवत्वम् अहं जीवः अहम् अमुकः इति आरम्भः एव समस्यायाः आरम्भस्य कारणम् इति उच्यते, अथवा सर्व समस्यायाः आरम्भकम् इति उच्यते। तदेव बोद्धव्यम्। एतद् बुद्धं चेत् अन्ततो गत्वा यत्र अहं वृत्तिः अस्ति, इदं वृत्तिः अस्ति, तत्र अहम् इति वृत्तिः कथं प्राप्तम्, इदमिति वृत्तिः कथम् अभवत्, एतस्य बोधः सम्भवति। यदा एतस्य बोधः सम्भवति तदा आत्मस्वरूपबोधः सम्भवत्येव, तदा अविद्यानिवृत्तिः अपि सम्भवति। आहत्य एषा एव प्रक्रिया अत्र आरब्धा अस्ति। इदानीम् एतम् एव विषयम् अग्रे वक्तुम् आरभ्यते। अर्थाध्यासः ज्ञानाध्यासः एतत् सर्वं कथं प्राप्यते इति कथनस्य तात्पर्यमस्ति। अग्रिमश्लोकं पश्यामः। अहंकारस्य तादात्म्यम् अहंकारस्य तादात्म्यम् चिच्छाया देह साक्षिभिः चिच्छाया देहसाक्षिभिः सहजं कर्मजं भ्रान्ति सहजं कर्मजं भ्रान्ति जन्यं च त्रिविधं क्रमात् जन्यं च त्रिविधं क्रमात् अहंकारस्य तादात्म्यम् चिच्छाया देहसाक्षिभिः सहजं सहजं कर्मजं भ्रान्ति जन्यं च त्रिविधं क्रमात् अहंकारस्य तादात्म्यं चिच्छाया देह साक्षिभिः सहजं कर्मजं भ्रांतिजन्यं च त्रिविधं क्रमात्। पदच्छेदस्य आवश्यकता एव नास्ति, सर्वाणि अपि पदानि स्वतन्त्राणि सन्ति। अहंकारस्य तादात्म्यं चिच्छाया देह साक्षिभिः।
चिच्छाया देह साक्षिभिः सह तृतीयान्तम् अस्ति सहयोगे इति स्वीकरणीयम् चिच्छाया देह साक्षिभिः सह अहंकारस्य तादात्म्यम् क्रमात् सहजं कर्मजं भ्रांतिजन्यं च इति त्रिविधं वर्तते वर्तते इति क्रियापदमध्यार्थव्यम् इति अन्वयः चित् छाया देह साक्षिभिः चित् छाया इति एकं पदम् अभवत् चित् छाया पूर्वम् आगतमासीत् चित् छायावेशतः चितः चैतन्यस्य छाया इति चितिः चितेः छाया इति चितेः चिदः वा चैतन्यस्य वा चेतनस्य वा इति वक्तुं शक्नुमः तस्य छाया इति एकम् देहः इति अपरम् साक्षी इति अपरम् त्रयः अंशाः अभवन् अर्थात् चिच्छाया च देहश्च साक्षी च इति इतरेतर द्वंद्व समासेन चिच्छाया देह साक्षिणः तैः चिच्छाया देह साक्षिभिः सह किं भवति तादात्म्यं भवति कस्य तादात्म्यं भवति अहंकारस्य तादात्म्यं चिच्छायया सह भवति देहेन सह भवति साक्षिभिः सह भवति यदा चिच्छायया सह भवति तदा अहं वृत्तिः इदं वृत्तिः इति पूर्वं सूचितम् चिच्छायायाः अंतःकरणेन सह तादात्म्यम् इति एकम् अपरं किमस्ति देहेन सह तादात्म्यम् देहेन सह तादात्म्यम् अर्थात् सूक्ष्म देह तो अंतःकरणस्य भागः अस्ति अतः पृथक् कर्तुम् आवश्यकता नास्ति परं स्थूल देहः अस्ति स्थूल देहेन सह अपि तादात्म्यं प्राप्यते स्थूल देहेन सह यदा तादात्म्यं भवति तदा अपरं किं साक्षी चैतन्यम् यदस्ति साक्षिणा सह यत् तादात्म्यं प्राप्यते एतत् त्रिविधमपि तादात्म्यं कीदृशमस्ति इति बोधयितुम् एतत् एकवारं स्वरूपतया अवबुद्धं चेत् इत्युक्ते रोगः इति अस्ति रोगस्य निदानम् इति प्राप्तव्यम् रोगस्य निदानं यदि प्राप्तं तर्हि औषधं स्वीकर्तुं शक्यते औषधानि सन्ति परन्तु निदानं न प्राप्तं किं निमित्तं रोगः कथम अभवत् किं कारणम् एतस्य मूलं कुत्र अस्ति एतत् सर्वं ज्ञातं चेत् तदर्थं किम् औषधं स्वीकरणीयम् बोधः भवति अतः इदानीं यदि निदानं प्राप्तं चेत् तस्य उपायः अपि प्राप्यते एव निदानं प्राप्तव्यं चेत् कुत्र उपायः करणीयः इति स्पष्टं भवति अतः त्रिषु कुत्र उपायं कर्तुं शक्नुमः कीदृशम् उपायं कर्तुं शक्नुमः कुत्र उपायस्य आवश्यकता नास्ति इति अन्तरं दर्शयितुम् इति कारणम् इति उपायं दर्शयितुमेव अत्र विवरणमस्ति अस्तु इदानीं पश्यामः शब्दशः अहंकारस्य तादात्म्यम् इत्युक्ते अंतःकरणम् तस्य अंतःकरणस्य तादात्म्यम् प्रप्रथमं केन सह अभवत् चिच्छायया सह अभवत् चैतन्यस्य प्रतिबिम्बत्वं तत्र प्राप्तम् इत्यर्थः अतः चिदाभासेन सह चिच्छायया सह अंतःकरणस्य संपर्कः अभवत् संबन्धः अभवत् तादात्म्यम् इत्युक्ते संबन्धः संबन्धः अभवत् तदा अंतःकरणम् अहं तया विद्यमानं तदनन्तरमेव भवति आरम्भे संबन्धः प्राप्यते अनन्तरमेव अहं वृत्तिः उत्पद्यते यदा अहं वृत्तिः उत्पद्यते
तदा अहं वृत्ति उत्पद्यते चेत प्रथमं सूक्ष्म शरीरस्य एकमेकं भागम् अधिकृत्य पश्यामः। बुद्ध्या सह अहं वृत्ति भवति, तदा अहं ज्ञानी, अहम् अमुकः इति यतः निर्णयं करोति, निर्णयात्मिका बुद्धि अस्ति। अहं निर्णयकर्ता, अहं वदामि इत्यादि रीत्या मम सूचनां पालयतु। एतत् सर्वं यत्र मम सूचनां पालयतु, अहं निर्णयकर्ता, अहं वदामि, तत्र सर्वत्र मूलतः रोल् कस्य अस्ति? बुद्धेः अस्ति। अतः बुद्धिमधिकृत्य तथैव संकल्प विकल्पात्मकं मनः अधिकृत्य अनन्तरम् एतत्तु अभवत् संकल्प विकल्प रूपेण, एतद्वा तद्वा अथवा निर्णय रूपेण। परं रूपं पश्यति, कः वर्णः इति निर्णयं बुद्धिः करोति, तत्र सन्देहः नास्ति कः वर्णः। अयं वर्णः वा, एषः वर्णः वा, सः वर्णः वा इति विकल्पः भवितुमर्हति, तत्र पुनः बुद्धिः निर्णयं करोति, सः भिन्नः विषयः। परन्तु वर्णं कथम् अवलोक्यते? नेत्रेण, चक्षुभ्याम्। अतः तत्र चक्षुवृत्तिः इति भवति। एवं यदा पश्यति तदा वर्णम् अधिकृत्य तस्य वर्णस्य बोधः, ज्ञानम्। कदाचित् अयं वर्णः अन्यत्र अन्य पदार्थेषु दृष्टः, तदा तस्य वर्णस्य बोधः। इदानीं मम एव देहे वर्णः दृष्टः चेत् तत्र कथं वाक्यप्रयोगः भविष्यति, पदप्रयोगः भविष्यति? अहं गौरः, अहं कृष्णः। अतः मम वर्णम् अधिकृत्य गौरत्वं कृष्णत्वम् इति पदप्रयोगः चेत् अहं कृष्णः, अहं गौरः इति देहम् अधिकृत्य, वर्णम् अधिकृत्य, देहस्य आकारं प्रकारम् अधिकृत्य इन्द्रियादिभिः एव तस्य बोधः प्राप्यते। आहत्य क्रमेण क्रमशः अंतःकरणम् एतद् यत् अहंकारत्वम् आगतम् अंतःकरणे, तदेव तस्मादेव कारणात् तद् अग्रे यथा व्याप्यते बुद्धौ मनसि इन्द्रियेषु तथा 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 अहंकारं प्राप्य पदप्रयोगः अस्ति स्वस्य कृते तदेव। अतः एतदेव उच्यते तादात्म्येन एव तस्य संपूर्ण व्यवहारः संभवति। एवं चेत् एतदेव तादात्म्यं यदा अंतःकरणेन सह प्राप्यते, तदा अंतःकरणेन सह एतद् यत् तादात्म्यं प्राप्यते तत् तादात्म्यं कीदृशमस्ति? सहजम्। किमर्थं सहजम्? बहुवारम् अस्माभिः दृष्टान्तेन उच्यते। यथा दर्पणः अस्ति, दर्पणः इत्युक्ते मिरर्, तत्र वयं स्वरूपं पश्यामः। दर्पणः भित्तौ स्थापितः अस्ति, अतः दर्पणस्य पुरतः यत् किमपि अस्ति तदपि दर्शयति खलु। पुरतः वयं भवामः चेत् अस्मान् दर्शयति, अस्माभिः सह कश्चन काचन वा अस्ति चेत् तदपि दर्शयति। अस्माकं पृष्ठतः समीपे यत्र यत्र दर्पणे यावदपि समावेशः संभवति तत्सर्वं दृश्यते। एतमेव दर्पणं निष्कास्य अथवा एषः यः दर्पणः अस्ति सः दर्पणः अथवा अन्यः वा यदि भित्तिः अस्ति तस्यां दिशि स्थापयामः तर्हि भित्तेः दर्शनं भवेत् खलु। दर्पणं यदि गगनं प्रति स्थापयामः तर्हि गगनस्य दर्शनं भवेत्। रात्रि चेत् तारकाः तत्र दृश्येरन्, चेत् सूर्यः वा यत्किमपि अस्ति अथवा गगने पक्षी गच्छति चेत् तं पक्षिणमपि द्रष्टुं शक्नुमः तस्मिन् दर्पणे। अयमेव दर्पणः यदि अधः भूमिं प्रति स्थाप्यते तर्हि वयं दर्पणे भूमेः प्रतिबिम्बनं द्रष्टुं न शक्नुमः। परं तस्मिन् दर्पणे भूमेः प्रतिबिम्बनं भवेत् उत न भवेत्? भवेदेव।
अतः दर्पणः कुत्रापि तिष्ठतु 24 hours सदा सर्वदा तस्मिन् प्रतिबिम्बनं भवति भवति भवत्येव तदस्ति सहजम् इत्युक्ते तदर्थं नान्यः कश्चन प्रयत्नः वा किमपि अपेक्षितं दर्पणः यत्र भविष्यति तत्र विद्यमानस्य प्रतिबिम्बनं भविष्यति एव तद्वत् एव अंतःकरणं यत्र भविष्यति तत्र चैतन्यस्य प्रतिबिम्बनं भविष्यति एव किमर्थं चैतन्यं कुत्र नास्ति नास्ति चेत् तत्र न भवेत् चैतन्यं सर्वत्र अस्ति पुनः अयं दर्पणः दृष्टान्तस्य तु वन साइड अस्ति अंतःकरण रूप दर्पणः तु तस्य साइड एवं वक्तुं न शक्यते इत्युक्ते चैतन्यम् अति सूक्ष्मं सुसूक्ष्मम् इति चैतन्यं सर्वत्र तस्य चैतन्यस्य व्याप्तिः अस्ति तर्हि किं तस्मिन् दर्पणे अथवा अंतःकरण रूप दर्पणे दर्पणे इत्युक्ते अंतःकरणे तस्य चैतन्यस्य व्याप्ति अस्ति वा नास्ति अस्ति यथा अग्नौ यदा अयोगोलः स्थापितः तर्हि अग्नौ स्थापितः अयोगोलः अग्निवत् यदा भवति तदा तस्मिन् अयोगोले अग्निः केवलम् उपरितन भागे एव भवति अथवा संपूर्णे अयोगोलके अग्निः व्याप्ता भवति संपूर्णे अयोगोलके अग्निः व्याप्ता भवति यतः अयोगोलकापेक्षया अग्निः सूक्ष्म पदार्थः अस्ति अग्नेः किम् उत्पद्यते आपः अद्भ्यः पृथ्वी तावदन्तरम् अस्ति अयोगोलः साक्षात् पृथ्वी रूपत्वमेव अस्ति रूपः पृथ्वी रूपम् अस्ति एवं चेत् अस्माभिः अवबोद्धुं शक्यते चैतन्यं तु ततोपि सूक्ष्मम् अस्ति सुसूक्ष्मम् अस्ति सर्वव्याप्तं सर्वत्र अस्ति तर्हि सर्वत्र अस्ति चेत् अंतःकरणं यत्र कुत्रापि भवतु तत्र चैतन्यम् अस्ति वा नास्ति अस्ति यथा जले शर्करां स्थापयति चेत् शर्करायाः माधुर्यं जले कुत्र भविष्यति सर्वत्र पात्रं स्वीकृत्य आदौ शर्करा स्थापिता अनन्तरं जलं स्थापितम् अनन्तरं जम्बीरमपि स्थापितं जम्बीररसः स्थापितः इदानीम् आरम्भे पिबति चेत् किञ्चित् कालं यावत् केवलं जम्बीररसं पिबति अनन्तरं जलं पिबति अनन्तरं शर्करां खादति इति अस्ति वा अथवा तस्मिन् जले सर्वत्र जम्बीररसः शर्करा च द्वयोः मिश्रणम् अस्ति अतः यथा एतद् तद्वत् अंतःकरणं कुत्रापि भवतु चैतन्यं तु सर्वत्र विद्यमानम् अस्ति अतः तस्य विद्यमानस्य चैतन्यस्य प्रतिबिम्बनं सदा सर्वदा तस्मिन् अंतःकरणे भवति भविष्यति अत्र एतद् यत् तादात्म्यम् उच्यते तत् तादात्म्यं कीदृशम् अस्ति सहजम् एतत् स्पष्टम् प्रथमम् अंतःकरणस्य चिच्छायया सह यत् तादात्म्यं प्राप्तं तत् तादात्म्यं स्वरूपतः कीदृशम् अस्ति सहजम् अर्थात अन्यस्य प्रयत्नस्य आवश्यकता तत्र न भवति यदि अन्यस्य प्रयत्नस्य आवश्यकता अस्ति तर्हि तत् वयं रिवर्स् कर्तुं शक्नुमः पदार्थम् एकस्मात् प्रकोष्ठात् अपरस्मिन् प्रकोष्ठे स्थापितः चेत् तं पदार्थं वयं ततः आनेतुं शक्नुमः आकाशं कुत्र नयति आकाशं कुत्रापि नेतुं न शक्नोति तद्वत् एषा स्थितिः अस्ति अतः एतदभवत् सहजं तादात्म्यम्
इदानीं सहजं तादात्म्यं प्राप्य अहं वृत्तिः इदं वृत्तिः इति अभवत्। मनः बुद्धि चित्तम् अहंकारः एतद् अंतःकरणम् अंतःकरणे वृत्तयः ताः वृत्तयः पुनः इन्द्रियेषु अपि अर्थात इंद्रियैः सह तस्य एव अंतःकरणे विद्यमानं यत् तादात्म्यं तस्मिन् अंतःकरणे सूक्ष्म देह रूपेण यदा वयं गणनां कुर्मः तर्हि अंतःकरणम् अंतःकरणेन सह पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि पंच प्राणाः इति अधिकृत्य सूक्ष्म देहः अस्ति। अतः अंतःकरण संबंध कारणात् सूक्ष्म देहे अपि अर्थात सर्वेषु भागेषु अंगेषु तत्र तादात्म्यं प्राप्यते। उदाहरणं यथा अयोगोलकः अस्ति, अयोगोलकस्य उपरि एकं ताम्रपात्र ताम्रस्य आवरणं स्थापयति चेत् अयोगोलः अग्निसंपर्केण ताम्रः अपि तत्ताम्रमपि अग्निसंपर्कं प्राप्य उष्णं भविष्यति उत न भविष्यति। अथवा अयोगोलक मध्ये अयोगोलक निर्माणात् पूर्वम् अयोगोलक मध्ये कश्चन पदार्थः इत्युक्ते किञ्चित् जलं स्थापयतु। जलं स्थापितम् अयोगोलः यदा उष्णः भविष्यति तदा मध्ये विद्यमानं जलम् उष्णं भविष्यति उत न भविष्यति। अर्थात तस्य संपर्कद्वारा तस्मिन् सूक्ष्मदेहे विद्यमानं यत् किमपि अस्ति अंतःकरणेन सह अस्ति तस्मात् तत्रापि तस्य तादात्म्यं प्राप्यते। तादात्म्यं प्राप्यते। अहं वृत्तिः अस्ति, इदं वृत्तिः अस्ति, इदं तया ज्ञानम्। अतः अहं ब्राह्मणः, अहं क्षत्रियः, अहं व्यापारी, अहं वैद्यः, डॉक्टर, अहं इंजीनियर, अहं स्त्री, अहं पुरुषः, अहं बालः, अहं वृद्धः, अहं योगी, अहं वेदांती, अहं भक्तः। कति तादात्म्यानि सन्ति एकैकम् अधिकृत्य तत्र अस्माभिः उच्यते। अतः एतद् यत् तादात्म्यम् अस्ति एतत् तादात्म्यं केन सह प्राप्तं? देहेन सह। देहम् अधिकृत्य सूक्ष्म देहम् अधिकृत्य सूक्ष्म तादात्म्यम्, स्थूल देहम् अधिकृत्य स्थूल तादात्म्यम्। अतः एवं एतद् यत् तादात्म्यं प्राप्तं तत् तादात्म्यं देहेन सह अस्ति। देहः कथं प्राप्यते? कर्म द्वारा। एतस्मिन् जीवने यत्र वयं वेदांत श्रवणं कुर्वन्तः स्मः अत्र अस्माकं यानि सर्वाणि कर्माणि सन्ति तेषां कर्मणां परिणामः कः भवति? आगामि देह प्राप्तिः। इत्युक्ते इदानीन्तन यः देहः प्राप्तः अस्ति एषः देहः पूर्वजन्मनि कृतकर्मणां परिणामः अस्ति। एवं चेत् देहः देहेन सह अयम् एषः यः सम्बन्धः पूर्वदेहे अपि सम्बन्धः आसीत्। पूर्वदेहे यदि स्त्री आसीत् तर्हि अहं स्त्री इति वदति स्म खलु। एतस्मिन् देहे पुरुषः चेत् अहं पुरुषः इति वदति खलु। अतः पूर्वदेहेन सह तादात्म्यम् एतेन देहेन सह तादात्म्यम् अपरदेहः यदि सर्पस्य भवति तर्हि बहुवारं रज्जुसर्पः रज्जुसर्पः इति शृणुमः। यदि मरणकाले सर्पः सर्पाय भविष्यति चेत् अग्निजन्मनि सर्पः भवितुं शक्नोति। यदि सर्पः भवति तर्हि तत्र तेन सह तादात्म्यं प्राप्नोति चेत् तेन देहेन सह तादात्म्यम् अर्थात् यत्तद् देहं प्राप्य तेन देहेन सह एतद् यत् तादात्म्यम् अस्ति तत् तादात्म्यं कथमस्ति? कर्मजम्, कर्म द्वारा अस्ति। अत्र एतद्द्वयमपि ज्ञातव्यं। कर्मजं यत् तादात्म्यम् अस्ति तत् कर्मणः फलं भुक्त्वा समाप्यते। अतः देहस्य समाप्तिः इति एतस्य लिंक अग्रे भगवान् दर्शयिष्यति।
तृतीयं यत् तादात्म्यमस्ति अंतःकरणस्य चैतन्येन सह साक्षिभिः सह एतद् यत् तादात्म्यमस्ति तत् तादात्म्यमुच्यते भ्रांतिजम। भ्रांतिजन्यम अर्थात भ्रांतेः जायते इति भ्रांतिजम भ्रांतिजन्यम भ्रांति द्वारा उत्पन्नमस्ति इत्युक्ते वास्तविकं नास्ति एव। चैतन्येन सह तादात्म्यम् एतद् वास्तविकं नास्ति। कथं चिदाभासमधिकृत्य एव एतत् तादात्म्यमस्ति। चिदाभासमधिकृत्य तादात्म्यम् इत्युक्ते आभासः तु आभासः एव अस्ति। प्रतिबिम्बं प्रतिबिम्बः तु प्रतिबिम्बः एव। प्रतिबिम्बः न तु बिम्बः। बिम्बस्यैव प्रतिबिम्बनं भवति। प्रतिबिम्बः न तु बिम्बः परन्तु तस्य प्रतिबिम्बनम् इति पश्यति चेत् चैतन्येन सह कदापि तादात्म्यं नास्त्येव न सम्भवत्येव। तथापि अहम् इति प्रतीयते। यदा अहम् इति प्रतीयते तदा अहं प्रमाता, अहं कर्ता, अहं भोक्ता, अहं मुखः, अहं स्त्री, अहं पुरुषः, ब्राह्मणः, वैश्यः इत्यादि सर्वविध अहङ्काराः एतत् सर्वविधमपि तादात्म्यं यदस्ति तत् तादात्म्यं वस्तुतः यत्र यस्मिन् चैतन्ये क्रिया नास्ति, संगः नास्ति, संबंधः नास्ति, गुणाः न सन्ति, आकाराः न सन्ति, धर्माः न सन्ति, निर्धर्मकः, अगुणः, अक्रियः, असंगः, सर्वव्यापकः अयं चेतनः तदेव अहं। तेन सह यः सर्वव्यापकः सः 5 फुट पर्यन्तम् अथवा 6 फुट पर्यन्तं कथं भवितुं शक्नोति? सर्वव्यापकः अपि अस्ति, ओन्ली 6 फुट अपि अस्ति, न शक्यते। अमुक फुट अमुक इंच पर्यन्तमेव न शक्यते। अमुकाभारः 10 kg, 9 kg अथवा 90 kg अथवा 110 kg तावदेव कथं सम्भवति? न सम्भवति एव। तथापि अस्ति उच्यते। एतत् कथनं यदस्ति तद् कथमस्ति? भ्रमः एव अस्ति। अतः अयं सम्बन्धः कथमस्ति? भ्रान्तिजः सम्बन्धः अस्ति। आहत्य त्रिविध संबंधं सूचयित्वा कः संबंधः तिष्ठति, कः संबंधः नाशनीयः, कथं च नाशनीयः, कस्य नाशः कदा संभवति इदानीं न सूचयिष्यति तदर्थं पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति। हरि ओम। श्री गुरुभ्यो नमः। हरि ओम। धन्यवाद स्वामी जी। धन्यवाद स्वामी जी। प्रणाम। धन्यवाद स्वामी जी। नमस्ते स्वामी जी। स्वामी जी। धन्यवादः स्वामी जी। धन्यवादः स्वामी जी। ओम ओम ओम। कथमस्ति भगिनी? सम्यक् अस्ति।